सच्चिदानन्द नन्द गुरु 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 पुण्डरीकाक्षं सभायाभ्यन्तरशुचिः आवाहनं नारायणं पद्मभवं वसिष्ठं शक्तिं च तत्पुत्रपराशरं च व्यासं शुकं गौडपदं महन्तं गोविन्दयोगीन्द्रमथास्य शिष्यं श्रीशङ्कराचार्यमथास्य पद्मपादं च हस्तामलकं च शिष्यं तन्त्रोटकं वार्तिककारमन्यान् अस्मद्गुरुं सन्ततमानतोऽस्मि श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम् शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः यद्वारे निखिलानि लिम्पपरिषत् सिद्धिं विदत्ते निशम् श्रीमच्छ्रीलसितं जगद्गुरुपदं नत्वात्मतृप्तिं गता लोकाज्ञानपयोदपाटनदुरं श्रीशङ्करं शर्मदं ब्रह्मानन्द सरस्वती गुरुवरं ध्यायामि ज्योतिर्मयम् आवाहनं समर्पयामि श्री गुरुचरणकमलेभ्यो नमः आसनं समर्पयामि श्री गुरुचरणकमलेभ्यो नमः स्नानं समर्पयामि श्री गुरुचरणकमलेभ्यो नमः वस्त्रं समर्पयामि श्री गुरुचरणकमलेभ्यो नमः चन्दनं समर्पयामि श्री गुरुचरणकमलेभ्यो नमः अक्षतां समर्पयामि श्री गुरुचरणकमलेभ्यो नमः पुष्पं समर्पयामि श्री गुरुचरणकमलेभ्यो नमः धूपं समर्पयामि श्री गुरुचरणकमलेभ्यो नमः दीपं समर्पयामि श्री गुरुचरणकमलेभ्यो नमः आचमनीयं समर्पयामि श्री गुरुचरणकमलेभ्यो नमः नैवेद्यं समर्पयामि श्री गुरुचरणकमलेभ्यो नमः आचमनीयं समर्पयामि श्री गुरुचरणकमलेभ्यो नमः ताम्बूलं समर्पयामि श्री गुरुचरणकमलेभ्यो नमः श्रीफलं समर्पयामि
श्रीगुरुचरणकमलेभ्यो नमः। तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। श्रीब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं विश्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वदी साक्षीभूतं भावातीतं त्रिगुणसहितं सद्गुरुं तं नमामि। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। पुष्पाञ्जलिं समर्पयामि।